ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಕಾಲಭೈರವ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿದರೆ ಕಾಲಭೈರವ ದೇವರು ತುಂಬಾ ಬೇಗ ಪ್ರಸನ್ನರಾಗುತ್ತಾರೆ ಮತ್ತು ಅವರ ಆಶೀರ್ವಾದದಿಂದ ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಜನನ ಮರಣ ಚಕ್ರದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಾವು ಯೋಜಿಸಲು ಸಾಧ್ಯವಾಗದಷ್ಟು ಪುಣ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಇದನ್ನು ಮಂತ್ರದಲ್ಲಿ ವಿಚಿತ್ರ ಪುಣ್ಯವರ್ಧನ ಅನ್ನುವ ಪದದ ಮೂಲಕ ಹೇಳಲಾಗಿದೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀಮತ್ ಶಂಕರಾಚಾರ್ಯರು ಬರೆದಿರುವುದು ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಶ್ರೀ ಅರ್ಜುನರಿಗೆ ಒಂದು ಬುದ್ಧಿ ಮಾತನ್ನು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಸ್ಪರ್ಶಾಸ್ತು ಕೌಂತೇಯ ಶೀತೋಷ್ಣ ಸುಖ ದುಃಖದಾಹ ಆಗಮೋ ನಿತ್ಯ ಸಾಕ್ಷ ಸ್ವಭಾರತ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೇಗಿದೆ ಅರ್ಜುನನೆ ಶೀತೋಷ್ಣ ಸುಖ ಬಾಹ್ಯ ಸೃಷ್ಟಿಯ ಪದಾರ್ಥಗಳ ಸಂಗಡ ಇಂದ್ರಿಯಗಳಿಗೆ ಆಗುವ ಸಂಯೋಗಗಳಿಗೆ ಉತ್ಪತ್ತಿ ನಾಶಗಳುಂಟು ಅವು ಅನಿತ್ಯವಾಗಿವೆ ಅವುಗಳನ್ನು ನೀನು ಸಹಿಸು ಎಂದು ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ನಮೋ ಕಾಲಭೈರವ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿ ಪಠಂತಿಯೇ ಮನೋಹರಂ क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्र कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् <crawlett ten hundred leaves> ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् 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 विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् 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 विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् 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 विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् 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 विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् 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 विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्र पुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्र पुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्र पुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् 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 कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् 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 विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् क्तिसाधकम् विचित्र पुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् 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 विचित्र पुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकं पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् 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 पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकं पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् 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 पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम् कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधकम् विचित्रपुण्यवर्धनम्